एकदा एकस्मिन् ग्रामे द्वौ मार्जरौ निवसतः स्म। द्वौ प्रियमित्रे आस्तां। तौ एकीभूय क्रीडितवन्तौ, सुप्तवन्तौ, सर्वत्रापि गतवन्तौ च। अकस्मात् एकस्मिन् दिने मार्जाराभ्याम् आहारः न प्राप्तः। तौ मार्जारौ आहारस्य अन्वेषणम् अकुरुताम्। तदा ताभ्याम् एका रोटिका उपलब्धा। तौ द्वौ अपि रोटिकां पूर्णमपि खादितुम् इष्टवन्तौ, यतः तयोः महती बुभुक्षा आसीत्। तौ युद्धवन्तौ। एकः मार्जारः एवम् अवदत्, अहमेव रोटिकां प्रथमम् अपश्यं, मह्यं देहि इति। अपरः मार्जारः अवदत्, न, अहमेव रोटिकां प्रथमम् अपश्यं, मह्यं देहि इति। वृक्षस्य उपरि उपविशन् एकः वानरः एतत् युद्धं दृष्ट्वा अचिन्तयत्, सा रोटिका रुचिरा भाति, अहं प्राप्नोमि चेत् सम्यक् भवेत् इति। सः मार्जारयोः समीपम् आगत्य एवम् उक्तवान्, मित्रे, किमर्थं भवन्तौ युद्धं कुरुतः? अहं रोटिकायाः समानविभागं कृत्वा युद्धस्य समाधानं करोमि। मार्जारौ वानरस्य उपायम् अङ्गीकृतवन्तौ। वानरः तां रोटिकां द्विधा व्यभजत्, परन्तु सः प्रयत्नपूर्वकम् एकं बृहत् खण्डम् अपरं च लघुखण्डम् अकरोत्। अनन्तरं सः वानरः बृहत् खण्डात् किञ्चित् खादितवान्, परन्तु इदानीम् अपरः खण्डः बृहत् अभवत्। अतः सः वानरः प्रथमखण्डात् पुनः किञ्चित् खादितवान्। एवम् एव वानरः रोटिकां पूर्णमपि खादितवान्। अपि च मार्जारौ दृष्ट्वा हसन्नेव वृक्षम् आरोहति स्म। ताभ्यां मार्जाराभ्यां खादितुं किमपि न प्राप्तम्। यदा द्वे मित्रे युद्धं कुरुतः तदा तृतीयजनः एव सदा तेन लाभं प्राप्नोति। अतः वयं सदा एकमत्येन भवेम।